गत्वा सान्दीपनिमथ चतुष्षष्टिमात्रैः अहोभिः सर्वज्ञस्त्वं सह मुसलिना सर्वविद्यां गृहीत्वा पुत्रं नष्टं यमनिलयनात् आहृतं दक्षिणार्थं दत्वा तस्मै निजपुरमगाः नादयन् पाञ्चजन्यं स्मृत्वा स्मृत्वा पशुपसुदृशः प्रेमभारप्रणुन्नाः कारुण्येन त्वमपि विवशः हिणोः उद्धवं तम् किं चामुष्मै परमसुहृदे भक्तवर्याय तासां भक्त्युद्रेकं सकलभुवने दुर्लभम् दर्शयिष्यन् तन्वाहात्म्या प्रतिमपिशुनं गोकुलं प्राप्य सायं त्वद्वाताभिः बहु सरमयामास यशोदा प्रातः दृष्ट्वा मणिमयरथं शङ्किताः पङ्कजाक्षः श्रुत्वा प्राप्तं भवदनुचरं त्यक्तकार्याः समीयुः दृष्ट्वा चैनं त्वदुपमरसद्वेषभूषाभिरामम् स्मृत्वा स्मृत्वा तव विरसितानि उच्चकैः तानि तानि वृद्धालापाः कथमपि पुनः गद्गदां वाचमूचुः सौजन्यादीन् निजपरभिदामपि अलं विस्मरन्त्यः श्रीमन् किं त्वं पितृजन प्रेषितो निर्दयेन क्वासो कांतो नगरसुद्रशाम् हा हरे नाथ पायाह आश्लेषानं अमृतवपुषो हन्तते चुम्बनाना उन्मादानां कुहकवचसां विस्मरेत् कान्तकावा रासक्रीडा लुलितललितं विश्लतत्केशपाशम् मुन्दोद्भिन्नश्रमजलकणं लोभनीयं त्वदङ्गम् कारुण्याब्धे सकृदपि समालिङ्गितुं दर्शय इति प्रेमोन्मादाद् भुवनमदन त्वत्प्रिया स्वां विलेपुः एवं प्रायै विवशवचनैः आकुलाः

यत् कानिचिद्वासराणि त्वत्पोद्गानैः सहितमनिशं सर्वतो गेहकृत्यम् त्वद्वार्तेव प्रसरति सैव चोस्वापलापा यः त्वदनुकृतयः त्वन्मयं सर्वमेवं दृष्ट्वा तत्र व्यमुहदधिकं विस्मयात् उद्धवोयम् राधाया मे प्रियतमममिदं मत्प्रियैवं ब्रवीति त्वं किं मौनं कलयसि सखे मानिनी मत्प्रियेवा इत्याद्येव प्रवदति सखि त्वत्प्रियो निर्जनेमा इत्थं वादे अरमयदयं त्वत्प्रियाम् उत्पलाक्षी येषा अनुपगमनं केवलं कार्यभारात् विश्लेषेऽपि स्मरणदृढता सम्भवान् मास्तु खेदः ब्रह्मानन्दे मिलति न चिरात् सङ्गमो वा वियोगः तव गिरा सोकोत्तां भक्ति सकलुवनेीक्षिता न सुतावां शास्त्रौ किह तपसा गोपिकाभ्यो नमोस्तु പാഹി മാം ആമയാണ നാരായണ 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 നാരണ ारायण नारायण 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 श्र श्रीकृष्णार्पणवस्तु